कुचेलवृत्तान्तः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। कुचेलनामा भवतः सतीर्थ्यतां गतस्य सान्दीपनिमन्दिरे द्विजः। त्वदेकरागेण धनादिनिस्पृहो दिनानि निन्ये प्रशमी गृहाश्रमी। समानशीलापि तदीयवल्लभा तथैव नो चित्तजयं समेयुषी। कदाचिदूचे बत वृत्तिलब्धये रमापतिः खिन्न सखा निषेव्यते। इतीरितोऽयं प्रियया क्षुधार्तया जुगुप्समानोऽपि धने मदावहे। तदा त्वदालोकनकौतुकात्ययौ वहन् पटान्ते पृथुकानुपायनम्। गतोऽयमाश्चर्यमयीं भवत्पुरीं गृहेषु शैब्या भवनं समेयिवान्। प्रविश्य वैकुण्ठमिवापनिर्वृतिं तवातिसम्भावनया तु किं पुनः। प्रपूजितं तं प्रियया च वीजितं करे गृहीत्वा कथयः पुरा कृतं। यदिन्धनार्तं गुरुदारचोदितैः अपर्तुवर्षं तदमर्षिकानने। त्रपाजुषोऽस्मात् पृथुकं बलादतः प्रगृह्य मुष्टौ सकृदाशिते त्वया। कृतं कृतं नन्वियतेति सम्भ्रमात् रमा किलोपेत्यकरं रुरोधते। भक्तेषु भक्तेन समानितस्त्वया पुरीं वसन्नेकनिशां महासुखम्। बतापरेत्युर्द्रविणं विनाययौ विचित्ररूपस्तव खल्वनुग्रहः। यदि ह्ययाचिष्यमदास्त्यदच्युतो वदामि भार्यां किमिति व्रजन्नसौ। त्वदुक्तिलीलास्मितमग्नधीः पुनः क्रमादपश्यन्मणिदीप्रमालयम्। किं मार्गविभ्रंश इति भ्रमन् क्षणं गृहं प्रविष्टः सददर्श वल्लभां। सखीपरीतां मणिहेमभूषितां बुबोध च त्वत्करुणां महाद्भुतां। सरत्नशालासु वसन्नपि स्वयं समुन्नमद्भक्तिभरोमृतं ययौ। त्वमेव मापूरितभक्तवाञ्छितो मरुत्पुराधीश हरस्व मे गदान्।